प्रधानमंत्री नरेन्द्र मोदी अद्य दृश्य श्रव्य माध्यमेन गुजरात प्रदेश से सूरत नगरे प्राकृतिक कृषि सम्मेलन संबोधयिष्यति। सूरते प्राकृतिक कृषि माध्यमेन साफल्यमर्जका सहस्राधिका कृषका हितधारकाश्च सम्मेलने उपस्थिता भविष्यन्ति। गुजरात प्रदेश से मुख्यमंत्री राज्यपालो अपि कार्यक्रमे भागं ग्रहीष्यतः। केन्द्रीय गृहमन्त्रिणः अमितशाहस्य अध्यक्षे जयपुरनगरे आयोजितम् उत्तराञ्चलिक परिषदः 30तमम् उपवेशनम्। अन्तर्राज्य विवादः, आन्तरिक सुरक्षा, परिवहनम्, उद्योगाः, जलविद्युत् प्रकरणैः सह प्रमुखे प्रकरणेषु चर्चा विहिता। अमरनाथ दुर्घटनायां षोडश जनाः मृत्युमुपगताः, षष्ट्यधिकाः जनाः व्रणिताश्च। उपराज्यपालेन दुष्प्रभावितानां स्थितिः सम्पृष्टा। सैन्य अर्धसैन्यबलानां रक्षोद्धाराभियानं, लुप्तजनानां अन्वेषणं च प्रवर्तते। पवित्रा यात्रा स्थायीरूपेण स्थगिता। महाराष्ट्र प्रदेशस्य पंढरपुर मन्दिरे अद्य महापूजानुष्ठानम्। निखिले हि विश्वे हिन्दूधर्मावलम्बिनां मध्ये अस्याः पूजायाः विशेष महत्ता अस्ति। भगवतः विठ्ठलस्य मातुः रुक्मिणीदेव्याः महापूजायामस्यां सहभागितायै पंढरपुरक्षेत्रे लक्षाधिकाः भक्ताः उपस्थिताः जाताः। देशे सोत्साहं ईद उल जुहा पर्व मन्यते। राष्ट्रपतिना रामनाथ कोविंदेन ईद उल जुहायाः पूर्व संध्यायां देशवासिभ्यः वर्धापनानि प्रदत्तानि। ईद उल जुहायाः उत्सवः मानवतायै बलिदान सेवयोः प्रतीकभूतः। श्रीलंकायां प्रदर्शनकारिषु भीषण रोषः। प्रधानमन्त्रिणः रानिल विक्रमसिंघे इत्यस्य निवासगृहं भस्मीकृतं प्रदर्शनकारिभिः। प्रधानमन्त्रिणा कृता त्यागपत्रस्य घोषणा। तत्रैव राष्ट्रपतिः जुलाई मासस्य त्रयोदश दिनांके राष्ट्रपतिपदं त्यक्ष्यति। श्रीलंकायाः राष्ट्रपतिनः आधिकारिकः आवासः ध्वस्तः कृतः प्रदर्शनकारिभिः। क्रीडा वार्तासु। विम्बल्डन प्रतियोगितायाः महिला एकल स्पर्धां कजाकिस्तान देशस्य एलिना रिबाकिना विजितवती। ट्यूनिशिया देशस्य ओन्स जेबुर त्रीणि षट् षट् द्वे अंकैः पराभूता। एलिना रिबाकिनायाः इदं प्रथमं विजयम्। तत्रैव पुरुष एकलस्य अन्तिमे चक्रे अद्य नोवाक जोकोविच निक किरजियोस अनयोर्मध्ये द्वन्द्वः। बर्मिंघम नगरे क्रीडिते द्वितीये विंशति प्रतिविंशति द्वन्द्वे भारतेन इंग्लैंड देशं 49 अंकैः पराजितम्। रविन्द्र जडेजा 44 अंकान् समर्ज्य उत्कृष्टं प्रदर्शनम् अकरोत्। इंग्लैंड दलं 121 अंकान् समर्ज्य पराभूतम्। अद्य क्रीड्यते श्रृंखलायाः अंतिमो द्वन्द्वः। अभिवादये। अहमस्मि प्रज्ञा, अत्र भवतां भवतीनां च स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ विशदीकृताः वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अद्य दृश्य श्रव्य संवाद तंत्रेण प्राकृतिक कृषि सम्मेलनं संबोधयिष्यति। एषः कार्यक्रमः गुजरात प्रदेशस्य सूरत नगरे आयोज्यते। अस्मिन् सहस्राधिकाः कृषकाः भागं ग्रहीष्यन्ति। एतदतिरिच्य अपरे सर्वे पक्षाः उपस्थिताः भविष्यन्ति, ये हि प्राकृतिक कृषि माध्यमेन साफल्यम् अधिगतम्। स्वातन्त्रस्य अमृत महोत्सवस्य अन्तर्गतम् एतस्य वर्षस्य मार्च मासे आयोजितं गुजरात पंचायत महासम्मेलनं सम्बोधयता प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रत्येकस्य ग्रामस्य 75 कृषकाः प्राकृतिकरीत्या कृषिकार्यार्थं निवेदिताः आसन्। सूरत जनपदेन कृषक समूहाः, निर्वाचिताः प्रतिनिधयः, सहकारी संस्थाः, अन्य संस्थानानि च प्राकृतिक कृषिकार्यार्थं कृषकेभ्यः साहाय्यं कर्तुं प्रेरिताः। अस्यां श्रृंखलायां प्रत्येकस्मिन् ग्राम पंचायत स्तरे 75 कृषकाः चिताः। एतदर्थं 90 प्रतिभागेषु प्रशिक्षिताश्च। समग्रे जनपदे 140,000 अपि अधिकाः कृषकाः प्रशिक्षिताः सन्ति। केन्द्रीयः गृह सहकारिता मन्त्री अमित शाह यः जयपुरे उत्तर क्षेत्रीय परिषदः 30तमोपवेशनस्य अध्यक्षताम् अकरोत्। गृहमन्त्री उक्तवान् यत् अस्माभिः परिषदः उपवेशनानां गतिः भूरी वर्धिता। तेनोक्तं यत् परिषदि 75% अधिकानां प्रकरणानां समाधानं सर्वसहमत्या कृतम्।
इत्थम एका उत्तमा प्रक्रिया आरब्धा अस्ति। उपवेशनावधौ सप्तचत्वारिंशत् प्रकरणेषु पञ्चत्रिंशत् प्रकरणानां समाधानं प्राप्तम्। अत्र उपवेशने आन्तरिक सुरक्षा, सीमा विवादः, अन्तर्जालीय अपराधः, मादकद्रव्यव्यापारः, राज्यानां परस्परं सीमा विवादः, मार्ग परिवहनम्, उद्योगाः, जलविद्युत् चेत्येतेषु गभीर विषयेषु चर्चा जाता। परिषदः विगतम् उपवेशनम् एकोनविंशत्युत्तर द्विसहस्रतमे वर्षे चण्डीगढे आयोजितम् आसीत्। अमरनाथ गुहायाः समीपे अतिवृष्ट्या अधुनावधि 16 श्रद्धालवः मृत्युम् उपगताः, 50 च व्रणिताः जाता, अन्ये अनेके जनाः अधुनापि लुप्ताः सूच्यन्ते। सेना, राष्ट्रिय आपत् प्रबन्धन बलम्, राज्य आपत् प्रबन्धन बलम्, अन्यानि च आपन्मोचन बलानि च युद्धस्थरे तीर्थयात्रिणां रक्षोद्धार कार्याभियाने संलग्नानि सन्ति। उपराज्यपालः मनोज सिन्हा एतस्य रक्षोद्धार कार्याभियानस्य समीक्षायै शनिवासरे एकं उच्चस्तरीयम् उपवेशनम् आकारितवान्। उपराज्यपालेन उक्तं यत् यथा शीघ्रं अवकराणाम् अपसारणाय प्रयासाः करणीयाः। रक्षा महानिदेशकः उपराज्यपालं व्रणितानां श्रद्धालूनां विषये सूचितवान् यत् अधिकांशतः व्रणिताः पूर्वमेव चिकित्सानन्तरं मुक्ताः, सम्प्रति केचन अन्ये उपचर्यन्ते, परञ्च ते अपि 24 होरासु चिकित्सालयात् मुक्ताः भविष्यन्ति। अभी तक 16 डेड बॉडीज रिकवर की गई है और 5 लोगों को जिंदा बचाया गया है। अभी और भी लोगों के दबे होने की आशंका है, तो उसके लिए जो पैरामिलिट्री फोर्स है, सिक्योरिटी फोर्सेज है और NDRF है, इनका वर्क डिस्ट्रीब्यूशन करके ये वहाँ पर अभी भी लोगों को ट्रेस करने में लगी हुई है। ये बचाव कार्य कल शाम से चल रहा है, रात में भी कंटिन्यू रहा है, दिन में भी हमारी टीमें काम कर रही है और एडिशनल फोर्सेज भी वहाँ पहुँचाई गई हैं और एक कंटिन्यू रात में भी ये टीमें हमारी काम करती रहेंगी। प्रधानमंत्री नरेन्द्र मोदी जुलाई मासस्य 12 दिनांके झारखंड प्रदेशस्य देवघरे 16,000 कोटितः अपि अधिक रूप्यकाणां विभिन्नानां विकास परियोजनानां उद्घाटनं करिष्यति, आधारशिलां च स्थापयिष्यति। एताभिः परियोजनाभिः आधारभूत सुविधानां विकासः द्रुतगत्या भविष्यति, सम्पर्कः वर्धिष्यते, क्षेत्रीय जीवनम् अपि सरलं भविष्यति। एतेन पदक्षेपेण क्षेत्रस्य सामाजिकार्थिक समृद्धिः अपि भविष्यति। प्रधानमंत्री देवघर विमानपत्तनस्य उद्घाटनं करिष्यति, येन बाबा वैद्यनाथ धाम प्राप्तुं साक्षात् सुविधा उपलम्भयिष्यते। एतस्य निर्माणं प्रायः 400 कोटि रूप्यकाणां व्ययेन जातम्। श्रीमोदी बाबा वैद्यनाथ मन्दिरे दर्शनं पूजनं च करिष्यति। एतद् हि देशस्य 12 ज्योतिर्लिङ्गेषु अन्यतमम् अस्ति। एतस्मिन्नेव दिने प्रधानमंत्री सायं पटनायां बिहार विधानसभायाः शताब्दीक समारोहस्य समापन सत्रम् अपि संबोधयिष्यति। अत्रावसे निर्मितं शताब्दी स्मृत स्तंभम् अपि उद्घाटयिष्यति प्रधानमंत्री। अद्य पंढरपुरपुरे महायात्रा आयोज्यते। समस्ते अपि विश्वे हिंदू धर्मावलंबिनां कृते एतस्याः यात्रायाः अतितराम महत्वम् अस्ति। गतेभ्यः 700 वर्षेभ्यः महाराष्ट्रस्य पंढरपुरे आषाढमासस्य शुक्लपक्षे एकादश्यां तिथौ एतस्याः महायात्रायाः आयोजनं भवति। एषा यात्रा वैष्णवजनानां कुम्भत्वेन अपि विख्याता अस्ति। पंढरपुर मन्दिरं भगवते श्रीकृष्णाय समर्पितम् अस्ति। अत्र श्रीकृष्णः विठोबात्वेन प्रसिद्धः अस्ति, अतः एतत् विठोबा मन्दिरम् अपि उच्यते। मन्दिरमेतत् विठ्ठल रुक्मिणी मन्दिरत्वेन अपि प्रथितः अस्ति। प्रत्येकस्मिन् वर्षे देवशैन्येकादश्याः अवसरे पंढरपुरे लक्षाधिकाः श्रद्धालवः भगवतः विठ्ठलस्य मातुः रुक्मिण्याः महापूजाम् अवलोकयितुम् आगच्छन्ति। श्रीलंका देशे आर्थिक संकटेन राजनीतिकं संकटम् अपि गहनायते। क्रोधातिरेकेन प्रदर्शनकारिभिः प्रधानमन्त्रिणः रानिल विक्रमसिंघे इत्यस्य निवासगृहं भस्मीकृतम्। प्रकरणस्यास्य मध्ये राष्ट्रपति गोटबाया राजपक्षे वर्येण घोषितं यत् जुलाई मासस्य 13 दिनांके सः राष्ट्रपतिपदं त्यक्ष्यति। आन्दोलित प्रदर्शनकारिणाम् आक्रोशं परिलक्ष्य शनिवासरे राष्ट्रपतिः गोटबाया राजपक्षे स्वीयं निवासगृहं त्यक्त्वा अगच्छत्। प्रधानमन्त्री रानिल विक्रमसिंघे अपि त्यागपत्रस्य घोषणामकरोत्।
संचार वार्तानुसारं श्रीलंका देशे आर्थिक संकटानन्तरम् अपि च जनेषु प्रधानमन्त्री चरम महिन्द्रा राजपक्षे वर्यं प्रति असन्तोषानन्तरं महिन्द्रा राजपक्षे अपि मई मासे त्यागपत्रम् आदात्। एतदनन्तरं मई मासस्य द्वादश दिनांके रानिल विक्रम सिंघे प्रधानमन्त्री रूपेण चितः आसीत्। गत दिवसद्वये श्रीलंकायां गभीर स्थिति कारणात् शुक्रवासरात् तत्र कर्फ्यू इत्यस्य घोषणा कृता। अस्मिन् संकटावधौ शनिवासरे प्रधानमंत्री रानिल विक्रमसिंघे इत्यमुनापि त्यागपत्रस्य घोषणा विहिता। सः मात्र ऊनषष्टि दिवसेभ्यः एव श्रीलंकायाः प्रधानमंत्री वर्तते। गतदिवसे कांग्रेस दलम् आतंकवाद वृद्धये आरोपयत भाजपा प्रवक्त्रा संवित पात्रा इत्यमुना संचारवार्ता संबोधिता। तेन भणितम् आश्चर्योऽयमस्ति यत् तुष्टीकरण राजनीत्यां प्रवृत्तं कांग्रेस दलं देशस्य द्वाविंशति स्थलेषु आतंकवाद विषये वार्ताहर सम्मेलनम् आयोजयति। सहैव तेन संयुक्त प्रगतिशील संयुतेः अध्यक्षा सोनिया गांधी अपि अस्मिन् प्रकरणे विनिन्दिता। कांग्रेसाध्यक्षया सह कांग्रेस दलस्य नेतारं राहुल गांधिनमपि आतंकवाद वृद्ध्यर्थम् आलोच्य संवित पात्रा अवोचत् यत् राहुल गांधिना जवाहरलाल नेहरू विश्वविद्यालयं गत्या तस्व परिसरे विवादितोद्घोषाः समर्थिताः। गतमासे राजस्थान प्रदेशस्य उदयपुर नगरे कन्हैयालालस्य नृशंस हत्या प्रकरण विरोधे रोषं प्रकटयता विश्व हिंदू परिषदा सह सामाजिक धार्मिक संघटनैः शनिवासरे दिल्ल्यां संकल्पयात्रा प्रस्थिता। मंडी हाउस स्थलात् प्रारभ्य जंतर मंतर पर्यन्तं यात्रा भवत्। अस्मिन् अवधौ देशस्य नैकेषु स्थलेषु गतदिवसेषु जातां हिंदूनां हत्यामालक्ष्यं रोषः प्रकट्यते। तस्यां यात्रायां संघटने कथितं यत् देशः संविधान रीत्या एव प्रचलिष्यति। शनिवासरे महाराष्ट्र प्रदेशस्य मुख्यमंत्री एकनाथ शिंदे अवोचत् यत् प्रदेशस्य विकासमालक्ष्यैव प्रशासनमिदं विरचितम्। महाराष्ट्रस्य मुख्यमंत्री एकनाथ शिंदे स्वीयं कार्यकालं पूर्णयितुम् अथ च भारतीय जनता पार्टी इति दलेन सह संयुत्यां निर्वाचनं जेतुं विश्वासं प्राकटयत्। महाराष्ट्र प्रदेशस्य उपमुख्यमंत्री देवेन्द्र फडणवीसः अकथयत् सः प्रदेशस्य मुख्यमंत्रिणः समर्थने अस्ति, प्रशासनस्य साफल्यं तेषां प्राथमिकता। प्रदेशस्य मुख्यमंत्री एकनाथ शिंदे उपमुख्यमंत्री देवेन्द्र फडणवीसः दिल्ली यात्रा विषये केन्द्रीय मंत्रिभिः वरिष्ठ नेतृभिश्च सह मेलनं व्यधत्ताम्। विश्वस्य लोकप्रिय नेतासु अन्यतमस्य जापान देशस्य प्रधानमंत्री चरस्य शिंजो आबे इत्यस्य अंतिम संस्कार प्रक्रिया जुलाई मासस्य द्वादश दिनांके मंगलवासरे विधास्यते। शिंजो वर्यस्य हत्यानन्तरं निखिले हि विश्वे शोकस्थितिः वर्तते। समग्रे विश्वे जनाः आबे वर्यं प्रति श्रद्धाञ्जलिः प्रकटयन्ति। जापानस्य यस्मिन् नारा नगरे हत्या जाता ततः तस्य पार्थिवः शरीरः जापानस्य राजधानीं टोक्यो प्रति नीतः। तस्य अंतिम संस्कारे निखिल विश्वतः नैकानां राजनेतॄणां अन्येषां प्रमुख जनानां उपस्थितिः संभाव्यते। चतुर्भुज सुरक्षा संवाद समूहस्य क्रीडा वार्तासु विम्बल्डन टेनिस महिला एकल स्पर्धा मालिकायां एकस्याः नूतनायाः तारिकायाः उदयः जातः। कजाकिस्तानस्य एलिना रिबाकीना वर्तमान वर्षीया स्पर्धा मालिकां जितवती। तया 3-2, 6-2, 6-2 इत्येतैः अंकांतरालैः ट्यूनेशिया देशीया ओन्स जेम्बुरः पराजिता। भारत इंग्लैंड देशयोः मध्ये अनुवर्तमानायाः स्पर्धा त्रयात्मिकायाः 20-20 क्रिकेट श्रृंखलायाः द्वितीया स्पर्धा यः भारतेन 49 धावनांकैः जिता। श्रृंखला च स्वायत्तीकृता। प्रथमे द्वन्द्वे भारतेन 50 धावनांकैः विजयः प्राप्तः आसीत्। श्रृंखलायाः तृतीया स्पर्धा रविवासरे नॉटिंघमे आयोजयिष्यते। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।